संस्कृतचार्यभ्यश्च नमो नमः। वाल्मीकिमहर्षिः रामायणमहाकाव्यस्य माध्यमेन जगतः धर्ममार्गस्य मार्गदर्शनार्थं वेदानां सारं च ददात्। धर्ममूर्तेः प्रतिरूपं श्रीरामचन्द्रस्वामिना जीवनवृत्तान्तं लोकाय दत्तं। कतियुगानि चेदपि रामायणस्य प्रसङ्गे कथा वर्तते। रामायणवासस्य उत्सवस्य भागत्वेन मम भाषा संस्कृताधलस्य केचन छात्राः रामायणस्य अत्यन्तं महत्त्वपूर्णं सीतापहरणम् इति कथाभागं सर्वेषाम् आशीर्वादेन भवद्भ्यः पुरतः प्रस्तुवन्ति। प्रणामं मुनिवर्य। प्रणामं। भवान् उपविश्य किञ्चित् विश्रामं करोतु। मम पति शीघ्रमेव आगमिष्यति। सा भवन्तं सम्यक् सत्कारं करिष्यति। क्षम्यतां देवी, अहम् अन्यगृहेषु प्रवेशं कर्तुं न शक्नोमि। अतः कृपया अत्रागत्य भिक्षां ददातु। अस्तु मुनिवर्य। अहम् अयोध्याधिपति दशरथपुत्र श्रीरामस्य पत्नी अस्मि। आवामनुजः लक्ष्मणेन सह पितृवाक्यपरिपालनार्थम् अस्मिन् कानने वसामः। वीरदशरथनन्दनो वा? श्रुतं मया। अस्तु, किमर्थं मां भिक्षां दातुं विलम्बः? देहि, ये त्वं मां भिक्षां दातुम् इच्छसि तर्हि अहं पृच्छामि। न मुनिश्रेष्ठ न, अहं तत्रैव आगत्य भिक्षां दास्यामि।
माता सीता मातार्थं सत्यवाभवान् अहं जटायु नामारुणस्य पुत्र एकः वृद्धपक्षी त्वम् अवरोधं करोषि मम मार्गात् बहिः तिष्ठतु पश्यतु वृद्धस्य बलम् अनुज लक्ष्मण मम कारणात् अय्यो एतत् मम दोषः क्षम्यता माता भवतीं रक्षितुं शक्तवान् परमपदं प्राप्तुं पक्षिदेवा लक्ष्मण रक्षन्तु राम लक्ष्मण मां रक्षन्तु राम लक्ष्मण मां रक्षन्तु सः मारीचोर्णमः राक्षसः तं मया हतः लक्ष्मण किमर्थं पर्णशालायां सीतां त्यक्त्वा एकाकी आगतवान् तया सह आगमनीयं खलु अरे भ्राता किं कृतवान् भवान् आगच्छतु क्रूरपशवः राक्षसः सीतां हर्तुं पूर्वम् आवः तत्र भवेव आगच्छतु लक्ष्मण पश्यतु आश्रमस्य निकटे युद्धस्य लक्षणं सीतामिच्छन्तः राक्षसः परस्परं युद्धं कृतवन्तः इति भाति पश्यतु सीता कुत्र इति सीते मम प्राणवल्लभे कुत्रासि त्वमपि मां त्यक्त्वा गतवती वा सीता मम सीता पश्यतु तत्र कोऽपि बृहज्जन्तुः भूमौ बन्धः इति भाति शीघ्रं चल क्षम्यतां नाहं जन्तुः जटायुनाम
लक्ष्मण किञ्चित् जलमानयतु। लक्ष्मण पश्यतु, पक्षिसन्नपि स्त्रीरक्षां कर्तुं स्वप्राणानपि त्यक्त्वा युद्धं कृतवान्। सर्वभूतेषु भगवान् अन्तर्यामी भवति। लक्ष्मण अयं पक्षिश्रेष्ठस्य भौतिकशरीरं यथायोग्यं संस्कर्तुं यदा आवश्यकं तत्कुरु। पक्षीराजं हत्वा येन स्त्रीशक्तेः अपमानं कृतं तत् महापरिणामं तस्मै ज्ञापयिष्यामि। दुष्टं रावणं तस्य कुलं नाशे जगतोऽन्ते पाठः भविष्यति। यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः। रामायणस्य एकेन कथाभागेन मनुष्याणां कृते कियानि गोवा भवन्तु परमं पदं प्राप्तुं मार्गदर्शकं भविष्यति। अतः पश्यन्तु रामायणम् आत्मरामो भवतु। जयतु संस्कृतं, जयतु भारतम्।